श्रीमद् वाल्मीकिरामायणम् अरण्यकाण्डं त्रिषष्टितमः सर्गः। स राजपुत्रः प्रियया विहीनः, शोकेन मोहेन च पीड्यमानः, विषादयन् भ्रातरमात्ररूपा मातरूपो भूयो विषादं प्रविवेश तीव्रम्। स लक्ष्मणं शोकवशाभियन्नं वशाभियपन्नम् शोके निमग्नो विपुले तु रामः उवाच वाक्यं व्यसनानुरूपम्। मुष्णं विनिश्वस्य रुदन् स शोकः, न मद्विदो दुष्कृतकर्मकारी, मन्ये द्वितीयोऽस्ति वसुन्धरायां, शोकानुशोको हि परम्पराया, मामेति भिन्दन् हृदयं मनश्च। पूर्वं मया नूनमभीप्सितानि पापानि कर्माण्यसकृत् कृतानि, तत्रायमघातपतितो विपाको दुःखेन दुःखं यदहं विशामि। राज्यप्रणाशः स्वजनैर्वियोगः, पितुर्विनाशो जननी वियोगः, सर्वाणि मे लक्ष्मणशोकवेगम् अपूरयन्ति प्रविचिन्तितानि। सर्वं तु दुःखं मम लक्ष्मणेदं, शान्तं शरीरे वनमेत्य क्लेशं, सीतावियोगात् पुनरभ्यति अभ्युतिदीर्णं काष्ठैरिवाग्नि सहसोपदीप्तः। सा नूनमार्या मम राक्षसेन ह्यभ्याहृताकं समुपेत्य भीरुः। अप्यस्वरं सुस्वर विप्रलापा भयेन विक्रांदितवत्य भीक्ष्णं। तौ लोहितस्य प्रियदर्शनस्य सदोचितावृत्तम् अचन्दनस्य वृत्तौ स्तनौ शानित पङ्कदिग्धौ। नूनं प्रियाय मम नाभिपातः, तत्श्लक्ष्ण सुव्यक्तं मृदुप्रलापं तस्य, मुखं कच्चिदकेशभारं रक्षो वशं नूनमुपागताय। न भ्राजते रागुमुखे यतेन्दुः तां हारपाशस्य सदोचितान्तां, ग्रीवां प्रियाय मम सुव्रतायाः। रक्षांसि नूनं परिपीतवन्ती शून्ये हि भित्त्वा रुधिराशनानि, मया विहीना विजने वने सा रक्षोभिरावृत्य विकृष्यमाणा। नूनं विनादं कुररीव दीना सा मुक्तवत्या यता कान्तरे नेत्रा। अस्मिन् मया सार्धमुदारशीला शिलातले पूर्वमुपोपविष्टा, कान्तस्मिता लक्ष्मणजातः सा त्वामाह सीता बहुवाक्यजातं। गोदावरीयं सरितां वरिष्ठा प्रिया प्रियाया मम नित्यकालाम्। अप्यत्र गच्छेदिति चिन्तयामि, नैकाकिनी यातिः सा कदाचित्। पद्मानना पद्मपलाशनेत्रा पद्मानि वा नेतुमा अभिप्रयाता, तदव्ययुक्तं नहि सा कदाचिन्मया, मया विना गच्छति पङ्गजानि। कामं त्विदं पुष्पितवृक्षषण्डं नानाविधैः पक्षिगणैरुपेतं, वनं प्रयातानु तदप्ययुक्तम् एकाकिनी साति बिभेति भीरुः। आदित्य भो लोककृता कृतज्ञ लोकस्य सत्यानृत कर्म साक्षिन्, मम प्रिया सा क्व गता हृता वा, शंसस्व मे शोकः तस्य सर्वं। लोकेषु सर्वेषु न नास्ति किञ्चित् अत्तेन यत्तेन नित्यं विदितं भवेत्।
शंसस्ववायोकुलपालिनीं तां मृताहृता वा पतिवर्तते वा इतीव तं शोकविधेयदेहं रामं विसंज्ञं विलपन्तमेव उवाच सौमित्रिरधीनसत्त्वो न्यायेत् स्थितः कालयुतं च वाक्यं शोकं विसृज्याद्य धृतिं भजस्व सोत्साहता चास्तु विमार्गने स्याः उत्साहवन्तो हि नरा न लोके सीदन्ति कर्म स्वति दुष्करेषु इतीव सौमित्रिमुदग्रपौरुषं ब्रुवन्तमार्तं रघुवंशसत्तमः न चिन्तयामास धृतिं विमुक्तवान् पुनश्च दुःखं सददत्युपागमत् इत्याशी श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे त्रिषष्टितमः सर्गः।